हस्ते गन्धाक्षतो पुष्पाणि गृहीत्वा शान्तिपाठं पठेतः हरिः ओं नमो भद्राः क्रतो यन्तो विश्वतो दगदासो अपरेता सौदविदः देवानो यदा सदमिति वृते असन्नप्रायुवो रक्षितारो दिवे देवानां भद्रासु मतिर्जो यदां देवानागुरातिरविनो निवर्ततां देवानागुसखमुपसे देवा वयं देवानायो प्रतिरन्तु जीवसे तान्वर्वयानि विदाहो महे वयं भगं मित्रमदिदेन्द्रक्षमश्रियमार्यमणं वरुणगं सोमवसिना सरस्वतेनः सुभगमयस्करता तन्नो वातो मयो पुवातु वेगदन्तन्माता पृथवे तद्वेदाद्यो हौमाणः सोमसुतो मयो भुवस्तदशिना शृणुतान्निष्ण्यायुवं मातमेशानं जगदस्तस्पतिन्दियञ्जिन्वमवसे होमहे वयं मा पूखानो यथा वेदसामसद्गृहे रक्षिता वायुरदुलः स्वस्तये स्वस्ति न इन्द्रो वृद्धसर्वाः स्वस्ति नः पूखा विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्ठानेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहदस्वा मरुतः वृष्टिमातरः शुभं यावानो विदधे कुजगमयः अग्निर्जिह्वा मानवः शूरचक्षसो विश्वैनो देवा अवसागमन्निः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येम च प्रजाजद्राः स्थिरैरङ्गै सुष्ठुवागं स्वस्तनो बिभ्यसे महे परिदञ्जदायुः सतमेन्नो शरदो अन्ति देवाजद्रानशकराजरचन्दनो नाम पुत्रासौ यत्र पितरो भवन्ति मानो मर्यारेरिखदा गिर्गन्तोः आदितिर्द्यो रवितिरन्तरिक्षमादितिर्माता सपिता कपुत्राः विद्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जानित्वं मान्यतो यतः समेहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः विश्वानि देव सवितर्दुरितानि परासो वा यद्भद्रन्तन्नाकुवाद्योः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुण शान्तिः शान्तिरेव शान्तिः सामा शान्तिः ॐ शान्तिः शान्तिः शान्तिर्भवतु सर्वारिषु शान्तिर्भवतु श्रीमन्महागणाधिपतये नमः वाणीर्गर्भाभ्यां नमः रुद्राभ्यां नमः मेघराभ्यां नमः लक्ष्मीनारायणाभ्यां नमः मातृपितृचरणकमलेभ्यो नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः स्थानदेवताभ्यो नमः वास्तुदेवताभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः सर्वेभ्यो ऋषिभ्यो नमः सर्वेभ्यो तीर्थेभ्यो नमः सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः अभिघ्नौमस्तु सुमुखाय नमः सुमुखस्य एकदन्तश्च कपिलो गजकर्णकः लम्बोदरस्य विघ्नो विघ्नाशो विनायकः धूमकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः द्वादशनामानि यापडे शृणुयादते विद्यारम्भे वाये च प्रवेशेन क्रमे तथा सङ्ग्रामे सङ्कटे चैवाभिवन्दतशरितायते तुलाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये अभिष्टसिद्ध्यर्थं पूजितो यासुरासुरे सर्वविघ्नहरस्मै गणाधिपतये नमः सर्वमाङ्गल्यमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते तदेव जगदं सुजनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपदे
स्मरामि तेषां कुतस्तेषां पराजया येषामिन्दिवरस्यामो हृदयचोदनार्दना यद् योगेश्वरा कृष्णो यद् पार्थो धनुर्धरा तत्र शरीरवियोगोतिर्भवानेतरमतिर्मम अनन्यासिद्धयन्तो मायेतनां परिभासते तेषां नित्यवियुक्तानां योगक्षेमं वहाम्यहं सर्वदेशकलकल्याणं महाजनं मित्रं नित्यं व्रजामि शरणं हरिं सर्वेश्वरं कालेषु द्रष्टैव देवादसत्यान्ते पुण्यशासनार्थं दण्डे दण्डपाणि वन्दे काशी गंगा भवानी मणिकर्णिका सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सिद्धि बुद्धि श्रीमन्मः गणाधिपतये नमः।